सिरे संकटनाशन विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे।
पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै न तास्मो न तास्मः नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै न तास्मो न तास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। नरदैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै न तास्मो न तास्मः नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै न तास्मो न तास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै न तास्मो न तास्मः नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै न तास्मो न तास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्ख पद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै न तास्मो न तास्मः नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै न तास्मो न तास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे
विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे पुनर्दैत्यं शमायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तायात्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे इति श्री पद्मपुराणे पृथो नारद संवादे सङ्कटनाशन विष्णु स्तोत्रम् सम्पूर्णम्।